कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः, विष्णुः पातु ललाटकं, शिवः पातु मम नेत्रे, शङ्करः पातु मे श्रुति, नासिकां पातु गणनाथः, वदनं पातु केशवः, जिह्वां पातु सरस्वती, कण्ठं पातु बृहस्पति, स्कन्धौ पातु महावीरः, भुजौ पातु जनार्दनः, करौ पातु धनाध्यक्षः, नखान् पातु प्रजापतिः, हृदयं पातु लक्ष्मीशः, उदरं पातु माधवः, नाभिं पातु जगन्नाथः, कटिं पातु पितामहः। पश्चिमे पातु वरुणः, वायव्यं पातु मारुतः, उत्तरे पातु कुबेरः, ऐशान्यां पातु शूलदृक्, ऊर्ध्वं पातु सुरश्रेष्ठाः, अधः पातु वसुधरा, अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा, रक्षन्तु मां देवा, रात्रौ रक्षन्तु दैवताः, सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं, सर्वशत्रुक्षयं कुर्यात् सर्वदेवता कवचं शुभम्। श्री सर्वदेवता रक्षा, कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः, विष्णुः पातु ललाटकं, शिवः पातु मम नेत्रे, शङ्करः पातु मे श्रुति, नासिकां पातु गणनाथः, वदनं पातु केशवः, जिह्वां पातु सरस्वती, कण्ठं पातु बृहस्पति, स्कन्धौ पातु महावीरः, भुजौ पातु जनार्दनः, करौ पातु धनाध्यक्षः,
प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः गुह्यं पातु महादेवः उरु पातु हरिः सदा जानुनी पातु सूर्यश्च जङ्घे पातु दिवाकरः पादौ पातु वासुदेवः सर्वङ्गं पातु शङ्करः पूर्वे पातु इन्द्रदेवः आग्नेयं पातु पावकः दक्षिणे पातु यमदेवः नैनरत्यां पातु राक्षसः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणाः सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुतिः नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पतिः स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे
पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् श्री सर्वदेवतारक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवताः देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् श्री सर्वदेवतारक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवताः देवताः मम सर्वभयनिवारणार्थं
शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः गुह्यं पातु महा
मासः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलधृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणाः सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् श्री सर्वदेवतारक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवताः देवताः मम सर्वभयनिवारणार्थं पाठे विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः
कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवताः देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः। जङ्घे पातु दिवाकरः पादौ पातु वासुदेवः सर्वङ्गं पातु शङ्करः पूर्वे पातु इन्द्रदेवः आग्नेयं पातु पावकः दक्षिणे पातु यमदेवः नैनरत्यां पातु राक्षसः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलधृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम्। श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवताः देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः
पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवताः देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः
कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकम् शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुतिः नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पतिः स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणा सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम्। श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकम् शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुतिः नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पतिः स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः
पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः गुह्यं पातु महादेवः उरु पातु हरिः सदा जानुनी पातु सूर्यश्च जङ्घे पातु दिवाकरः पादौ पातु वासुदेवः सर्वङ्गं पातु शङ्करः पूर्वे पातु इन्द्रदेवः आग्नेयं पातु पावकः दक्षिणे पातु यमदेवः नैनरत्यां पातु राक्षसः पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणाः सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवताकवचं शुभम् स्य श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः गुह्यं पातु महादेवः उरु पातु हरिः सदा जानुनी पातु सूर्यश्च जङ्घे पातु
कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु धनाध्यक्षः नखान् पातु प्रजापतिः हृदयं पातु लक्ष्मीशः उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः। पश्चिमे पातु वरुणः वायव्यं पातु मारुतः उत्तरे पातु कुबेरः ऐशान्यां पातु शूलदृक् ऊर्ध्वं पातु सुरश्रेष्ठाः अधः पातु वसुधरा अन्तर्बहिश्च मे पातु सर्वदेवगणाः सदा दिनं रक्षन्तु मां देवा रात्रौ रक्षन्तु दैवताः सर्वरोगभयं नाशयेत् सर्वविघ्नविनाशनं सर्वशत्रुक्षयं कुर्यात् सर्वदेवता कवचं शुभम्। श्री सर्वदेवता रक्षा कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सर्वदेवता देवताः मम सर्वभयनिवारणार्थं पाठे विनियोगः। ब्रह्मा पातु मे शिरः विष्णुः पातु ललाटकं शिवः पातु मम नेत्रे शङ्करः पातु मे श्रुति नासिकां पातु गणनाथः वदनं पातु केशवः जिह्वां पातु सरस्वती कण्ठं पातु बृहस्पति स्कन्धौ पातु महावीरः भुजौ पातु जनार्दनः करौ पातु
उदरं पातु माधवः नाभिं पातु जगन्नाथः कटिं पातु पितामहः गुह्यं पातु महादेवः उरु पातु हरिः सदा जानुनी पातु सूर्यश्च जङ्घे पातु दिवाकरः पादौ पातु वासुदेवः सर्वङ्गं पातु शङ्करः पूर्वे पातु इन्द्रदेवः आग्नेयं पातु पावकः दक्षिणे पातु यमदेवः नैनरत्यां पातु राक्षसः पश्चिमे पातु वरुणः वायव्ये